नरसय्य गुरु कृपया गीता ज्ञानं मया लभे। सद्गुरु प्रसादेन मंत्र सिद्धिर्मयि स्थिता। शनि भैरव कृपा पात्र सिद्धेश्वर गुरो आशिषः। शारदा पीठ संयुक्तो धर्म मार्गे प्रतिष्ठितः। पुष्पगिरौ मन्त्रलाभः चिन्नजीयर्याश्रमे कृपा। विरूपाक्षपदे भक्ति शृङ्गेरीशानुग्रहस्थिरः। माताज्याशिष संयुक्तो मौनस्वामी प्रसादभा। शङ्कराचार्य पादाब्ज सेवया स्थिरचेतसा। हनुमत्कृपया नित्यं व्यक्तित्व विकासकः। मानसवैद्यरूपश्च रचयिता च स्थितोरुस्म्यहम्। हरिशर्मेति विख्यातो गुरुपादधूलिधारक। काशीक्षेत्रे ममान्त्यन्तु गुरुपादार्चनं भवेत्। कृपया गीता ज्ञानं मया लभे। सद्गुरु प्रसादेन मंत्र सिद्धिर्मयि स्थिता। नरसै।